ఓం శ్రీ మాత్రే నమః. శ్రీ సిద్ధలక్ష్మీ స్తోత్రం. అస్య శ్రీ సిద్ధలక్ష్మీ స్తోత్రమంత్రస్య హిరణ్యగర్భఋషిః అనుష్టుప్ ఛందః శ్రీ మహాకాళీ మహాలక్ష్మీ మహాసరస్వత్యో దేవతాః శ్రీం బీజం హ్రీం శక్తిః క్లీం కీలకం మమ సర్వక్లేశపీడా పరిహారార్థం సర్వదుఃఖదారిద్ర్యనాశనార్థం सर्वकार्यसिद्ध्यर्थं श्री सिद्धिलक्ष्मी स्तोत्रपाठे विनियोगः. अथ ध्यानम्. ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूलपद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरीं श्रेष्ठां ध्यायेत् बालकुमारिकाम्. अधस्तोत्रम्. ओंकारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्धिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीं अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययं मकारः पुरुषो अव्यक्तो देवी प्रणव उच्यते सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपं व्यवस्थितम्. ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते. श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते. ह्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमला धनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते. क्लीङ्कारं कामरूपिण्यं कामना परिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते. श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मीं नमोऽस्तु ते. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते. प्रथमं त्र्यम्बका गौरी द्वितीयं वैष्णवी तदा तृतीयं कमला प्रोक्ता चतुर्थं सुन्दरी तदा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तदा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा नवमं खड्गिनी प्रोक्ता दशमं चैव देविका एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी. अथ फलश्रुतिः. एतत्स्तोत्रवरं देव्या ये पठन्ति सदा नराः सर्वापद्भ्यो विमुच्यन्ते नात्र कार्या विचारणा. एकमासं द्विमासं च त्रिमासं च चतुस्तथा पञ्चमासं च षण्मासं त्रिकालं यः सदा पठेत् ब्राह्मणः क्लेशितो दुःखी दारिद्र्यभयपीडितः जन्मान्तरसहस्रोत्तैर्मुच्यते सर्वकिल्बिषैः दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च शाकिनी भूतवेतालसर्पव्याघ्रनिपातने राजद्वारे सभास्थाने कारागृहनिबन्धने. ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते. सर्वपापहरा लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकाः लभते सर्वं पठे स्तोत्रं निरन्तरं. प्रार्थना. या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्के दैवकुले नरेन्द्रभवने गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भयात् सदा निश्चला. या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिः स्तनभरनमिता शुद्धवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता. इति श्री ब्रह्मपुराणे ईश्वरविष्णुसंवादे श्री सिद्धलक्ष्मी स्तोत्रम्. ओम श्रीमात्रे नमः.